परमेश्वरौ पार्वती परमेश्वरौ। हरि ओम। हरि ओम। आमां वदतु वीडियो अपि आन् करोतु। संस्कृत मातरम। नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणा सत्रं समाचर्यते। सर्वविदितमेव अस्मद् ऋषि परंपरा यत् मंगलाचरणं भवति। तामेव परंपराम् अनुसरन् अहं वैदिक मंगलाचरणार्थं मिश्रीलाल महोदयम् आह्वयामि। मिश्रीलाल महोदय वैदिक मंगलाचरणं करोतु इति। अवश्यमेव। नमो नमः सर्वेभ्यः। मया वैदिक मंगलाचरणाय अहं करोमि। ओम हरिः ओम मा भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनुर्भिर्वसेमहे देवहितं जदायुः शतमिन्नु शरदो यन्ते देवा यत्रा नशकरा जरसन्तनु नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिखता युर्गन्तोः आदितिर्देवोरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा आदितिः पञ्चजना आदितिर्जातमदितिर्जने त्वम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधे यतो यतः समीहसे ततो न अभयं कुरु सन्नः कुरु प्रजाभ्यो अभयन्नः पशुभ्यः। ओम विश्वानि देव सवितुरि दुरितानि पराशुभ यद्भद्रा तन्नया शुभ। ओम शांति शांति शांतिः सुशांतिर्भवतु। धन्यवादः महोदय। अस्मिन्नेव क्रमे गणेश वंदना पश्चात यथा सरस्वती वंदना भवति। सरस्वती वंदनाय गीता वशिष्ठ महोदयम् आकारयामि। गीता वशिष्ठ महोदय सरस्वती वंदना प्रस्तौतु इति। सर्वेभ्यो नमो नमः। नमो नमः महोदय। तुषारे हार धवला या शुभ्रवस्त्रावृता या वीणा वरदण्डमण्डितकरा या श्वेत पद्मासना या ब्रह्माच्युत शंकर प्रभृतिभिः देव्यै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः शुक्लां ब्रह्म विचार सार परमां
जगद्व्यापिनीं वीणा पुस्तकधारिणीम् अभयदाम् जाड्या अन्धकारापहाम् हस्ते स्फटिकमालिकां विदधतीम् पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम् धन्यवादः। धन्यवादः महोदयायै। अस्मिन् एव क्रमे संस्थानगीतिकायै सीता महोदयाम् आकारयामि। सीता महोदया। हरि ओम्। श्रुतिसारभारविचारहारं ग्राहयत्प्रतिफलमलम् निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीयरचना शारदं गुणिमन्दिरम् भवभूति पञ्चमवेद भारत भावभवनचन्दिरम् कविकालिदास कलाकलापं दर्शयत् कविसंस्कृतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकं ऋतुपालिकाव्यविभावकम् पुरुषार्थपदसंसार्चकं प्रादेशिकं गुरुदर्शकम् भाषाप्रसारणधर्मनीलमलौकिकम् उत भावितम् योगप्रयोगपुरोहितादिसुरष्ट्रवैभवरक्षकम् निद्रानिमीलितचक्षुषां हृदमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् उत्तरप्रदेशजमद्भुतम्। हरि ओम्। धन्यवादः। संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् उत्तरप्रदेशजमद्भुतम्। अस्मिन् एव क्रमे अतिथिः देवो भव इति शास्त्रवचनम् अनुपालयन् समागतस्य अतिथेः वाग्पुष्पैः आतिथ्यं कर्तुं स्वागतगीताय अलका देवतर्षे महोदयां निवेदयामि। अलका महोदया अतिथीनां स्वागताय स्वागतगीतं प्रस्तौतु इति। नमो नमः सर्वेभ्यः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं
कुर्मः गुरो गीर्वाण भाषायां त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः दिनं नो धन्यतममेतत् इयं मङ्गलमयी बेला दिनं नो धन्यतममेतत् इयं मङ्गलमयी बेला वयं यद्बालकायेते त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविं त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः न काचित् भावना भक्तिः न काचित् साधना शक्तिः न काचित् भावना भक्तिः न काचित् साधना शक्तिः परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविं त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् निवेदन देव मे तदेवैकम् किमधिकं ब्रूमहे श्रीमन् निवेदन मे तदेवैकम् न बाला विस्मृतिं नेयाः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविं त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविं त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः धन्यवादः धन्यवाद स्वागतं कृतवती अग्रे व्याकरणे पुत्रेण आनन्दनं कर्तुं स्थानस्य प्रशिक्षका मीना कुमारी महोदयां निवेदयामि।
यत्पर्यन्तं ध्वनिः आयाति तत्पर्यन्तं वयम् एकं हरि ओम् अस्तु, चिन्ता नास्ति। श्रूयते वा? आमाम् आं महोदय श्रूयते श्रूयते। अधुना श्रूयते। सर्वेभ्यो नमस्कारः। वागार्थाविवसौक्तौ वागार्थौ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणा सत्रस्य आयोजनं क्रियते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसाः अस्मन्मध्ये समागताः सन्ति। एते तथा च एते महाभागाः झारखंड स्थितस्य गांधी मेमोरियल जिला मुख्यमंत्री उत्कृष्ट विद्यालयः रामगढ़ कैंट मध्ये सहायक आचार्य पदम् अलंकुर्वाणाः सन्ति। तथा च एते महाभागाः सम्प्रति झारखण्डस्य प्रान्तमन्त्री पदम् अलंकुर्वाणाः सन्ति संस्कृत भारत्याः। तथा च एते महाभागाः सम्पूर्ण जीवनं संस्कृताय दत्तवन्तः। एतेषां सम्पूर्ण कुटुम्बः संस्कृत परिवारः अस्ति, अर्थात् महोदयस्य गृहे पुत्रः पुत्री पत्नी सर्वे संस्कृतज्ञाः एव सन्ति। संस्कृतेनैव आचरणं कुर्वन्ति, संस्कृतेनैव वदन्तः सन्ति, अर्थात् महोदयस्य परिवारः संस्कृत परिवारः इति। तादृश व्यक्तित्वस्य अद्य वयं मार्गदर्शनं प्राप्स्यामः। अतः अहम् अस्मिन् सत्रे श्रीमन्तः पृथ्वीराज सिंह महाभागानां हार्दं स्वागतम् अभिनन्दनं च करोमि। अस्मिन्नेव क्रमे सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकाणां मान्य निदेशकानां विनय श्रीवास्तव महोदयानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तादृश योजना सर्वेक्षकाय भगवान सिंह चौहान महोदयानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखाणां सुधीष्ट कुमार मिश्र महाभागानामपि हार्दं स्वागतम् अभिनन्दनं च करोमि। योजना समन्वयने कक्षा प्रबंधने प्रशिक्षक प्रबंधने च निरन्तरं निरतानां प्रशिक्षण समन्वयकः नाम धीरज मैठाणी श्रीमान दिव्यरंजनः सुश्री राधा शर्मा इति एतेषां च हार्दं स्वागतम् अभिनन्दनं च करोमि। तत्र संचालने सहकृतवतो पूजा वाजपेयी मनीषा भगिनी विष्णु पाठकः शिव प्रताप मिश्र च एतेषामपि अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। कार्यक्रमे ये भागं गृहीष्यन्ति मंगलाचरणं गीतिका प्रतिभा प्रदर्शनम् इति एतेषु ये भागं ग्रहणं करिष्यन्ति तादृश शिक्षार्थीनां तथा अन्येषाम् उपस्थितानां अत्र अस्याः योजनायाः प्राणभूतानां शिक्षार्थीनाम् अन्य सामाजिकानां च हार्दं स्वागतं व्यवहरामि। सादरं धन्यवादाः। जयतु संस्कृतं वदतु भारतम्। धन्यवादः महोदयायै। अति उत्तमरीत्या महोदया परिचयं कारितवती, अतः पुनरेकवारं धन्यवादः। अस्मिन् एव क्रमे अनुभवकथनाय विमलदाते महोदयाम् आकारयामि। विमलदाते महोदया। धन्यवाद महोदय। अहं श्रीमती विमल दाते मीना महोदया
अस्मान् पाठयति। संस्कृत संभाषण कक्षायाम् अहं 20 दिवसपर्यन्तम् उपस्थितः आसम्। स्वानुभवान् भवद्भ्यः समक्षं प्रस्तुतं कर्तुमेव अद्य अहम् अत्र उपस्थिता अस्मि। ईदृशी कक्षा विषये न मे पूर्वं श्रुतम् आसीत्, अतो कौतूहलेन अहं कक्षायां सम्मिलिता अभूवम्। पूर्वात् एव अहं संस्कृत विद्यार्थिनी आसम्, परं संस्कृत संभाषणं मया न कदापि कृतम् आसीत्, अतो विषय मे बहु रोचते। अहं विशेषेण कौतूहलेन अद्य कक्षायां सम्मिलिता अभूवम्। विशेषतः संस्कृत व्याकरणः शुष्कः विषयः इति कथ्यते, परम् अस्माकं मीना महोदया व्याकरणम् अपि दत्तचित्तेन सावधान मनसा सरल सुसंस्कृत पद्धतिना अस्मान् पाठयति। पठनकाले अस्माभिः विषयान्तरं कृत्वा वारं वारं शङ्कान् समाधातुं प्रश्नाः कृताः आसन्, परं दत्तचित्तेन पाठयता मीना महोदया न कदापि रुष्टा अभवत्, न कदापि उद्विग्ना अभवत्, अपि तु सा प्रेम्णा सरल पद्धतिना एव अस्माकं शङ्का समाधानं करोति। तया स्व अध्यापन पद्धतिना अस्माकं हृदये संस्कृत पठन विषये संभाषण विषये च रुचिः जागृता कृता। एतदर्थे अहं स्वकृतज्ञतां तस्यां प्रति ज्ञापयामि। तथैव च अहं मीना महोदयां प्रति हृदयेन आभारं ज्ञापयामि। सत्यमेव उक्तं, सरस सुबोधा विश्वमनोज्ञा रुचिरा सरला कमनीया। अतो मन्मतेन सर्वैः गीर्वाण भारती भाषा संस्कृतं पठनीयम् एव। अद्य स्वसहाध्यायी बन्धु भगिनीभ्यः अहम् अपेक्षे यत् अद्य प्रभृति वयं परस्परं संस्कृत भाषायाम् एव सम्भाषणं करिष्यामः। स्व वक्तव्यस्य अन्ते अहम् उत्तर प्रदेश संस्कृत संस्थानं प्रति तथा च सर्व नेतृत्वकर्तानां प्रति स्व कृतज्ञतां ज्ञापयामि, तथा च शतशः धन्यवादान् अपि ज्ञापयामि, व्याहरामि। धन्यवादान् व्याहरामि। अस्तु, एवं धन्यवादः कृत्वा एव अहं स्ववाण्यां विरामं ददामि। धन्यवादः महोदय। धन्यवादः महोदयाय, अति उत्तमरीत्या अनुभवकथनं कृतवती, अतः धन्यवादः। अस्मिन्नेव क्रमे हास्यकणिकार्थं गरुणमहोदयाम् आकारयामि, हास्यकणिकां प्रस्तौतु इति। अस्तु, ध्वनिः न आगच्छति। अनुभवकथनाय अंजु महोदयाम् आह्वयामि। अंजु महोदया। सर्वेभ्यो नमो नमः। मम ध्वनि श्रूयते? सर्वेभ्यो नमो नमः। मम नाम अंजु मिश्रा। अहं रायबरेली जनपदस्य इन्द्रानगरे वसामि। अहं संस्कृतभाषायाः अनुभवः वक्तुम् इच्छामि। इतः पूर्वं न जानामि संस्कृत अत्यन्त सरला भाषा अस्ति। ऑनलाइन कक्षायाम् अहं दैनिक वस्तूनि, समय, संख्या, दिनस्य मम परिचयः च ज्ञातवती। महोदय बहु सरलतया पाठितवान्। संस्कृत भाषा भारतस्य प्राणभूता अस्ति। प्राचीनकाले सर्वे जनाः संस्कृत भाषायाम् एव वदन्ति स्म। एषा भाषा सर्वासां भाषाणां जननी वर्तते। वयं सर्वे स्वल्पेन प्रयत्नेन नित्यजीवने संस्कृतस्य प्रयोगं कर्तुं शक्नुमः। एषा भाषा विश्वस्य प्रसिद्धा भाषा अस्ति। संस्कृत भारतस्य आत्मा अस्ति। संस्कृत भाषायाः माध्यमेन
गीता रामायणं भागवत इत्यादि पठितुं शक्नोमि। संस्कृत भाषा इत्युक्ते संस्कारयुक्ता भाषा अस्ति। संस्कृत सरला भाषा अस्ति, कठिना भाषा नास्ति। संस्कृत भाषायाः प्रचारं प्रसारं वयं सर्वे मिलित्वा कुर्मः। एषा अस्माकं दायित्वम् अनुभवः च अस्ति। अत्र अपि धन्यवादस्य समयः आगतः। अहं धन्यवादं करोमि। पठतु संस्कृतं, वदतु संस्कृतं। धन्यवादः महोदय। विष्णु महोदय न श्रूयते। महोदय ध्वनि न श्रूयते। अधुना ध्वनिः गच्छति वा? अधुना आयाति आयाति आयाति। हरि ओम। आम् हरि ओम। आम् महोदय। श्रूयते श्रूयते। अस्तु, हास्यकर्णकां प्रस्तौतु इति। अस्तु, सर्वेभ्यो नमो नमः। अहम् एकां हास्यकरिकां वदामि। कथनस्य हेतुः अन्यः एव। पत्नी पीडितानां सभा सा अध्यक्षः कथनम् आरब्धवान्। एषा पत्नी पीडितानां सभा, अतः अत्र सर्वे पत्न्याः पीड्यमानाः एव स्मः। तदा कश्चित् उत्थाय उक्तवान्, नैव, अहं पत्नी पीडितः नास्मि इति। कथम् इति सर्वे आश्चर्यं प्रकटितवन्तः। तदा तस्य प्रतिवेशी उक्तवान्, तस्य पत्नी तं सूचितवती अस्ति यत् सभायां पत्नी पीडितः नास्मि इति। भवता यदि न उच्येत तर्हि सप्ताहं यावत् आहारं न दीयेत् इति। अतः सः तथा उक्तवान्। धन्यवादः। अस्तु, आदित्य महोदयः। आम् महोदय। सर्वेभ्यो नमो नमः। अहम् आदित्य रावत् भवतां सर्वेषां सम्मुखे स्वकीयम् अनुभवः वदामि। अहम् एतेषां कक्षाणां पूर्वे किञ्चिदपि संस्कृतं न जानामि आसम्, परन्तु इदानीम् अहं भवतां सर्वेषां सम्मुखे संस्कृतं वदने समर्थः अस्मि। अहम् इच्छामि यत् शीघ्रमेव तृतीयस्तरस्य प्रारम्भः भवेत्। अहं मम प्रशिक्षकान् बहु धन्यवादं ज्ञापयामि, या बहु सम्यक् रूपेण पाठयति। इतोपि च योगी आदित्यनाथ महोदयम् अपि बहु धन्यवादं ज्ञापयामि। धन्यवादः। पयसा कमलं कमलेन पयः, पयसा कमलेन विभाति सरः। मणिना वलयं वलयेन मणिः, मणिना वलयेन विभाति करः। शशिना च निशा निशया च शशि, शशिना निशया च विभाति नभः। भवता च सभा सभया च भवान्, भवता सभया च विभाम वयम्, भवता सभया च विभाम वयम्। यस्य वयं प्रतीक्षारतः स्मः सः समयः सः कालः आगतवान्। अतः अहम् अस्मिन् कार्यक्रमे महता सौभाग्येन समायाता संस्कृत परम विद्वान् आदरणीय पृथ्वीराज सिंह महोदयाः अस्मिन् मध्ये विराजमानाः सन्ति। एते महोदयाः सहायकाचार्य पदे गांधी मेमोरियल जनपद मुख्यमंत्री उत्कृष्ट विद्यालय रामगढ़ कैंठ झारखंडे कार्यरताः सन्ति एवं प्रांत मंत्री संस्कृत भारत्याः अपि सन्ति। अतः महोदयं निवेदयामि स्ववचोभिः अस्माकं सिञ्चयन्तु इति।
हरि ओम्। मम स्पष्टध्वनिः श्रूयते खलु? आम् आगच्छतु आं महोदय। महोदय आयाति। रत्नाकराधोत्पदां हिमालयकिरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वन्दे भारतमातरम्। आत्मीयाः संस्कृतबान्धवः, भवन्तः सर्वे भगवतः कार्यं कर्तुम् एव संलग्नाः सन्ति। प्रियाः बान्धवः, अस्माकं सर्वेषां मनुष्याणां यदा जन्म भवति, ईश्वरः अस्माकं कृते एकम् उद्देश्यं प्रयोजनमपि निश्चितं करोति। तद् उद्देश्यं तस्य उद्देश्यनिमित्तम् एव प्रकृतिः अस्मान् नियोजयति। भवन्तः सर्वे संस्कृतकर्मणि संलग्नाः अभवन्। एतत् अकारणम् एव नास्ति। भवन्तः यदि चिन्तयन्तः स्युः यत् वयं भाषां पठितुम् अत्र संलग्नाः अभवम्, तर्हि वास्तविकं कार्यम् एतत् नास्ति। प्रयोजनमपि एतत् भवता मनसि यत् स्यात् कदाचित् तत् न स्यात्। यतोहि अकारणं किमपि न भवति। प्रकृतिः यस्य जनस्य यत्र नियोजनं कर्तुम् इच्छति तत्रैव जनः नियोजितः भवति। तं कोऽपि मार्गच्युतं कर्तुं न शक्नोति, पृथक् कर्मणि योजितुमपि न शक्नोति। पुनश्च प्रकृतिः यं जनं यत्र न नेतुम् इच्छति तत्र कोऽपि कथञ्चिदपि योजितुम् अपि न शक्यते। यदि करोति चेत् असफलता भवति। प्रकृतिः यत्र नियतं करोति, निश्चितं करोति, तस्मिन् कर्मणि यदि संलग्नः भवति चेत् भवतां हृदि आनन्दः अपि भवति, प्रसन्नता भवति, आनुकूल्यं भवति। भवतां कौशलम् अपि तत्र स्वयमेव आयाति, प्रकटितः भवति। भवन्तः कदाचित् अनुभवन्तः स्युः यत् भवन्तः यदा आरभ्य प्रत्यक्षरूपेण संस्कृतकक्षायां न स्युः, तथापि आभासीयरूपेण एव भवन्तः अत्र प्रशिक्षणं कृतवन्तः, प्राप्तवन्तः। तत्र उभयोः प्रशिक्षकस्य पुनः शिक्षार्थिनश्च अपि उभयोः आनन्दस्य अनुभूतिः समानम् अनुभूतं स्यात्। मीना भगिनी, पुनश्च मनीषा भगिनी, पूजा भगिनी, विष्णुकुमार महोदयः, शिवप्रताप महोदयः, एतेषाम् अथक परिश्रमः एवमेव अनायासेन न। अतः वयं सर्वे ईश्वरेण नियोजिताः। एतत् कार्यं कर्तुम् एव अस्माकं जन्म अस्ति इति अस्माभिः अङ्गीकरणीयः एव। एतत् कार्यम् ईश्वरीयं कार्यम् इति मत्वा अस्माभिः गौरवेण एतत् अस्माकं परमेश्वरस्य कार्यं, तस्य इच्छा। अतः तन मन धन इति काया वचसा एवं कर्मणा अस्माभिः एतत् कार्यम्, अस्य कार्यस्य सेवनं करणीयम्। अत्र प्रमादः इत्युक्ते ईश्वरस्य कार्ये प्रमादः, अस्माकम् अपराधः। संस्कृतकार्यं
संस्कृतस्य कार्यं विहाय संस्कृतकार्यं विहाय अस्माभिः अन्यचिन्तनं पापमेव। स्वस्य कृते मात्र चिन्तनं महापापं भवति। यः व्यक्तिरूपेण आत्मानं चिन्तयति, केवलं मम कृते किं कः लाभः, मम कार्यं किं, मया किं प्राप्तव्यं, मया किं करणीयं, तो एतत् सर्वं केवलम् आत्मकेन्द्रीकृतं यदि चिन्तनं कदाचित् भवति कस्यचित् अपि, सः सूक्ष्मः संकुचितः भवति। ईश्वरः तस्य कृते तथैव स्वल्पम् एव प्रसादं यच्छति, किन्तु यः समष्टिनिमित्तं चिन्तयति, समाजस्य विषये चिन्तयति, तत्र ईश्वरः मुक्ततया यच्छति। अहं चिन्तयामि मम जीवने, मम बाल्यकाले यदा अहं विद्यार्थीरूपेण आसं, भवता किञ्चित् ज्ञानार्थं भवतां सर्वेषाम् अनुभवः स्यात्, अहं स्व अनुभवान् वक्तुम् इच्छामि सन्तोषार्थं, यत् यदा अहं व्यक्तिरूपेण मात्र आसं, मम सामर्थ्यं बहु स्वल्पम् आसीत्। परिचये यथा भवन्तः अद्य उक्तवन्तः, तथा सामर्थ्यं मम नास्ति, तथापि भगवत्याः यदा कृपा अभवत्, यदा अहं संस्कृतमातुः सेवार्थम् आत्मानं यदा प्रवृत्तं कृतवान्, काशीं गतवान्, काश्यां जनाः यदा मम सामर्थ्यं पश्यन्ति स्म, तदा मम कार्यम् अहं किमर्थम् आगतवान् तत् शृण्वन्ति स्म, द्वयोः मध्ये तुलनं कुर्वन्ति स्म। अनन्तरं ते स्वयमेव प्राकृतिकमेव मम कृते ते वदन्ति स्म, पृथ्वीराजा भवान् एतस्य परिष्कारं करोतु, एतस्य परिष्कारं करोतु। इत्युक्ते प्रकृतिः संस्कृतमाता जनैः मुखात् प्रकटिता भूत्वा मार्गदर्शनं करोति स्म। शनैः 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 अहं परिष्कारं कृतवान्। समाजे यदा वयं गच्छामः, समाजाय यदा चिन्तयामः, तदा अस्माकं सामर्थ्यं संस्कृतमाता स्वयं चिन्तयति, रक्षयति, योगं क्षेमं द्वयमपि चिन्तयति। शनैः शनैः अहं समाजे विभिन्नदायित्वानि निर्वहन् अद्य अहं यत्र अस्मि, कदाचित् ममपि विश्वासः न आसीत्, अहम् एवं एतावतानि वर्षाणि एवं सामाजिकं जीवनं व्यतीतं कृत्वा पुनः तत्र सेवायां तत्र संयुक्तः भविष्यामि। यतोहि सिद्धता विषयकेन्द्रित तत्र सिद्धतां कर्तुं मम पार्श्वे समयः न भवति स्म। किन्तु अहं यदा परीक्षां लिखितवान् तदा दृष्टवान्, जनाः वर्ष आरभ्य तत्र सिद्धतायां संलग्नाः आसन्, तेषां चयनं न जातं। तत्र हैस्कूल् तत्र झारखण्ड टीजीटी परीक्षायां मम परीक्षायां सहजतया तत्र चयनं जातम्। एवं बहुत्र अहं दृष्टवान्। तु समाजे यदा वयं समाजाय किञ्चित् ईश्वरीयकार्यं विचिन्त्य गच्छामः, ईश्वरः अस्माकं वर्धनं करोति, संरक्षणं करोति। अतः एतत् मम विश्वासः, एषः विश्वासः मम, यत् भवन्तः सर्वे यदि संस्कृतम् अस्माकं कार्यमस्ति, ईश्वरीयं कार्यम् अस्ति इति मत्वा सर्वदा समर्पणभावेन यदा एतस्मिन् संलग्नः भवामः, संस्कृतेन सम्भाषणं कुर्मः, संस्कृतशास्त्राणाम् अध्ययनं कुर्मः, पुनः शास्त्रानुगुणं यथा शक्ति व्यवहरामः, निश्चयेन शास्त्राणां संवर्धनं भवति, अस्माकं कार्यकर्तॄणां भाषा संवर्धनं भवति, व्यक्तित्ववर्धनं भवति, संस्कारं वर्धते। तु भवन्तः सर्वे निश्चयेन उत्तमे कार्ये संलग्नाः सन्ति। ईश्वरः भवद्भ्यः सर्वेभ्यः एतत् कार्यं निश्चितं कृतवान् अस्ति। समाजे शनैः शनैः
ये याः समस्याः आगच्छन्तः सन्ति तस्मिन् अपि अस्माकं संस्कृतकार्यमाध्यमेन एव तत्र दायित्वं भवति। वयं तत्र अपि संघर्षं कुर्मः। यदा स्वदेशस्य विषये चिन्तयामः, देशस्य नागरिकाः वयम्, अस्माकं सर्वेषां दायित्वं भवति समाज रक्षणार्थं, समाजे स्वदेशी विषयाणां संरक्षणार्थं यदा वयं चिन्तयामः, स्वपर्यावरणविषये यदा चिन्तयामः, स्वभाषायाः विषये वयं यदा चिन्तयामः, पुनः अस्माकं स्वस्य कर्तव्यविषये यदा चिन्तयामः चेत् संस्कृतभाषायाः संवर्धनस्य अत्यन्तं महत्त्वं। संस्कृतभाषया वयं सम्भाषणेन शास्त्ररक्षणं कुर्मः एव, तेन तत्र निहितं पर्यावरणविषये वयं जानीमः, तस्य व्यापकरूपेण समाजे प्रसारणं कुर्मः। पुनश्च यदा स्वपरिवारस्य विषये चिन्तयामः, कुटुम्बप्रबोधनविषये वयं यदा चिन्तयामः, समाजे विघटनं जायमानमस्ति, वयं सर्वे अङ्गीकारं कुर्मः यथा अस्माकं ऋषिपरम्परा, अस्माकं वैदिकी परम्परा, यथा अस्माकं भारतीय परम्परा यथा अस्ति, सनातन संस्कारः यः अस्माकम् अस्ति तस्मिन् ह्रासं जायमानम् अस्ति। तया दृष्ट्या यदा वयं संस्कृतेन संलग्नाः भवामः, तेन अस्माकं कुटुम्बस्य रक्षणं भविष्यति। न्यूनातिन्यूनं स्वस्य कुटुम्बस्य रक्षणं निश्चयेन भविष्यति। अस्माकं सन्ततयः मार्गच्युताः न भविष्यन्ति। तर्हि संस्कृतम् अस्माकं कुटुम्बप्रबोधनाय, कुटुम्बरक्षणाय अत्यन्त आवश्यकम् अस्ति। संस्कृतं प्रबोधनदृष्ट्या बहु आवश्यकम्। सामाजिकसमरसतादृष्ट्या अपि अस्माकं संस्कृतस्य महत्त्वम् अस्ति। संस्कृतं यदि वयं जानीमः, अस्माकं शास्त्राणि सन्ति, तत्र सर्वत्र समरसता विषये एव सर्वत्र उल्लिखितम् अस्ति। अस्माकं महर्षि वाल्मीकिः आदिकविः, सः सामान्य वने निवासं कृतवान्। सः रत्नाकरतः शास्त्रं यदा शास्त्राणां ज्ञानं तस्य अभवत्, सः वाल्मीकिः अभवत्। तपोबलेन ऋषीणां कृपा अभवत्। शास्त्राध्ययनेन ऋषीणां कृपा भवति। ऋषीणां कृपया एकः यः असामान्यः आसीत्, अज्ञानरूपेण सः व्यवहाराचरणं करोति स्म, तस्य आचरणं श्रेष्ठम् अभवत्। सः आदिकविः अभवत्। महर्षि वाल्मीकि आदिकविः अभवत्। सः महाकाव्यं रचितवान्, अस्माकं प्रेरकः अभवत्। पुनः पर्यावरणसंरक्षणाय अस्माकं शास्त्रेषु बहु किमपि उद्धृतम् अस्ति। यदा वयं संस्कृताचरणं कुर्मः, शास्त्राध्ययनं कुर्मः, संस्कृतभाषया वयं व्यवहरामः, निश्चयेन तत्र गतिः अस्माकं विश्वासः आगच्छति। तेन अस्माकं तत्र विश्वासः वर्धते यत् वयं प्राकृतिकं जीवनं कथं जीवितुं शक्नुमः, श्रेष्ठजीवनं कथम् आचरितुं शक्नुमः, तथा अस्माकं निश्चयेन विश्वासः आगच्छति। महर्षि वाल्मीकिः व्यवहारविषये सम्यक् बोधयति। तत्र वाल्मीकिरामायणमध्ये भगवता तत्र महर्षि वाल्मीकि भगवता कथितमासीत् यत् धृतिर्मतिर् एवं किमपि श्लोकं भगवता
हनुमतः विषये सः एकं श्लोकस्मरणेन आगच्छति। धृतिराक्षमेयं किमपि अस्ति, चत्वारः गुणाः सः उल्लिखितवान् अस्ति। इत्युक्ते धृतिदाक्ष्यं किं तो तत्र मुख्य अस्ति कस्यचित् जीवने एते चत्वारः गुणाः यदा भवन्ति सः असफलः न भवति। सः उत्तमः प्रबन्धकः, उत्तमः नेतृत्वकर्ता, विजेता, उत्तमः व्यवसायी एवं उत्तमप्रबन्धकः भवितुं शक्नोति। तेन सः साधितवान् अस्ति। भवन्तः वाल्मीकिरामायणं यदि पठन्ति तो निश्चयेन तत्र सम्यक् अवगच्छन्ति। अहं किञ्चित् सङ्केतं करोमि, बहु सम्यक् श्लोकः न स्फुरति। तो निश्चयेन एतत् अस्माकम् एतत् सर्वम् अस्माकं दायित्वं। स्वदेशी विषये अस्माकं कृते स्वदेशी विषयाः अत्यन्त महत्त्वपूर्णः विषयः। अस्माकं कर्तव्यं स्वदेशस्य सर्वविधविषयाः ये आगच्छन्ति तेषां रक्षणं करणीयं, वर्धनं करणीयं। स्वदेशीविषये यत्किमपि आगच्छति, अस्माकं भाषा, अस्माकं भूषा, अस्माकं भाषणम्, अस्माकं भोजनम्, अस्माकं भ्रमणं, भजनं सर्वम् अस्माकं स्वदेशं भवेत्, तत् अस्माकं कर्तव्यं। किन्तु तदर्थं ज्ञातव्यं मूलम् अस्माकं सर्वासां भाषाणां जननी अस्माकं संस्कृतभाषा अस्ति। तो तत्र मूलस्य रक्षणं करणीयं चेत् कुर्वन्ति चेत् अस्माकम् एतासां शाखानामपि रक्षणं भवति, सर्वासां भाषाणां रक्षणं। अतः अस्माकम् एतेषु अवधातव्यं यत् अस्माकं परमं कर्तव्यम् एतत् संस्कृतस्य रक्षणं करणीयं, संस्कृतभाषायाः संवर्धनं, व्यवहारस्य परिष्कारं करणीयम्। एतादृशमेव ईश्वरः स्वयम् उक्तवान् अस्ति श्रीमद्भगवद्गीतायां। भवन्तः कदाचित् स्मरन्ति, बहु प्रचलितः गीतायां श्लोकः, सर्वे प्रायः स्मरन्ति। किं नाम, किम् उच्यते, धर्म यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजाम्यहम्। एवं किमर्थं आत्मानं सृजति? अधर्मस्य यदा संवर्धनं भवति तो धर्मस्य हानि भवति, तदा आत्मानं सृजति। पुनः तत्र धर्मसंस्थापनार्थाय इति वदति। तो ईश्वरस्य कार्यम् एव अस्माकं कार्यं, तदर्थम् अस्माकं जन्म। तो ईश्वरस्य कार्यं किमस्ति? धर्मकार्यं। यत्र अधर्मः भवति तस्य निषेधार्थं, तस्य समनार्थम् अस्माभिः अग्रे आगन्तव्यम्। इदानीं समाजे सर्वत्र विविध प्रकारेण एवं असामाजिकतत्त्वानि सन्ति। ते सर्वे तत्र संलग्नाः भवन्ति। किञ्चित् एव जनाः सन्ति, किन्तु ते प्रभावीरूपेण सर्वत्र दृश्यन्ते। अस्माकं परमं कर्तव्यं संस्कृत अनुरागिणां, यत्र अस्माभिः मुखरतया स्वव्यवहारं करणीयं, स्वदेशस्य व्यवहारं करणीयं। तदा ते ये अवाञ्छिताः जनाः व्यवहरन्ति यत् अकर्तव्यं कार्यं तत्सर्वं न करिष्यन्ति। अस्माकं ऐक्यं स्वरूपं दृष्ट्वा ते सर्वे समाप्ताः भविष्यन्ति, दूरं गमिष्यन्ति, भीताः भविष्यन्ति। अतः संस्कृतभाषा माध्यमेन आत्मीयाः बान्धवाः, एतेन माध्यमेन एव अस्माकं समाजस्य परिवर्तनं भवतु। तदर्थं किं नाम, स्वस्थाने स्वभावः आगच्छति यदि, एतादृशम् अस्माभिः चिन्तनीयं यत् स्वगृहे मम भाषा संस्कृतं भवेत्, मम गृहभाषा संस्कृतं भवेत्, मम प्रतिवेशिनां भाषा संस्कृतं भवेत्। अहं पठामि प्रथमम्, अनन्तरं कुटुम्बं पाठयामि प्रथमं, पुनः समाजे प्रतिवेशिनां
प्रथमं पाठयामः, अनन्तरं समाजं पाठयामः। एवं सर्वे यदा वयं चिन्तयामः, निश्चयेन अस्माकं यत् भगवत् कार्यं यदर्थं यस्मात् कारणात् अस्माकं संसारे जीवनम् अभवत्, स्वरूपं वयं प्राप्तवन्तः, तत् पूर्णं भविष्यति। यत् सूत्रम् अस्ति अस्माकं सूक्तिवाक्यं सर्वे तत्र वसुधैव कुटुम्बकम् इति निश्चयेन शीघ्रं वयं प्राप्नुमः। इत्युक्ते व्यक्तितः समष्टिपर्यन्तं, व्यष्टितः समष्टिपर्यन्तम् अस्माकं यथा पूर्वजैः ये अस्माकं ऋषयः उक्तवन्तः, शास्त्रेषु रचितवन्तः, उद्धृतवन्तः, तस्य साकारं कर्तुं वयमेव माध्यमाः, वयं ऋषिसन्ततयः। तादृशं साक्षात्कारं कर्तुम् अस्माभिः संस्कृतं पठनीयं। वयम् अहर्निशम् एतस्मिन् विषये चिन्तयामः, कार्याणि वयं सर्वं कुर्मः, कार्ये तत्र सूक्ष्म वयं किं नाम एतत् कार्यं बृहदस्ति, तत् कार्यं लघु अस्ति, एषा दृष्टिः समापनीया अस्ति। संस्कृतज्ञः तादृशं तु न चिन्तयिष्यन्ति यत् किमपि कार्यं लघु अस्ति वा बृहत् अस्ति। यस्मिन् अस्माकं कौशलम् अस्ति तस्मिन् कर्मणि वयं संलग्नः भूत्वा अस्माकं देशस्य, समाजस्य, स्वस्य सर्वेषां परिष्कारं कृत्वा संवर्धनं कुर्मः, संरक्षणं कुर्मः। अद्य किञ्चित् अहं यत् मीना भगिनी अस्माकम् उक्तवती, यथा पुनः अत्र अहम् अनुभवे श्रुतवान्, मङ्गलाचरणे मिश्रीलाल महोदयः, गीता भगिनी, संस्कृतवन्दनायां सीताराधा भगिनी, अलका भगिनी, अत्र विनय श्रीवास्तव महोदयः, अत्र तेषां संरक्षणे यत् संस्कृतस्य संवर्धनं संरक्षणं चलति, सुधीष्ट महोदयः अत्र अस्माकं पुरातनः मार्गदर्शकः, येषां संरक्षणे वयम् अद्य एतादृशं सामर्थ्यं प्राप्तवन्तः स्मः। तस्य सम्मुखे एव वयं यत् बोधितवान् सः, तत् वयं तस्मिन् विषये वयं चर्चयन्तः स्मः। सः स्व आत्म स्वरूपं सदृशः एव एवं निर्माणं यत् कृतवान् अस्ति, सः पुनः विमल महोदयः, विमल दत्ते महोदयः, सः स्वानुभवे उक्तवान्। विष्णु पाठक महोदयः कुर्वन् अस्ति, कृतवान्। अंजु भगिनी, गरुण महोदयः, पुनः आदित्य महोदयः, एते सर्वे यत् एकस्य तत्त्वस्य कृते एते ये कार्यं कृतवन्तः, एते वयं प्रकृत्या एकत्रीकृताः, है न, तु वयं सर्वे मिलित्वा एकमेव लक्ष्यं साधयन्तः स्मः, भगवतः कार्यं, भगवतः सृष्ट्याः परिष्करणं श्रेष्ठं कर्तुं वयं सर्वे संलग्नाः। भवन्तः मामपि अत्र आहूतवन्तः, एतदर्थं सर्वेभ्यः धन्यवादः। किञ्चित् अहं यत् मनसि आगतं तत्सर्वं किञ्चित् स्पर्शं कृत्वा उक्तवान्, न तु बोधितवान्। भवन्तः सर्वे मत्तः मम अपेक्षया प्रबुद्धाः सन्ति। धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः महोदयायै। बहु उत्तमरीत्या अस्माकं ज्ञानवर्धनाय वयं कथं स्वकीयजीवनस्य पालनं कुर्मः, राष्ट्रस्य पालनं कुर्मः, इतोपि आदिविषयः बहु लघु वाक्येन इतो बृहदि इति ज्ञानार्थं कृतवन्तः, अतः धन्यवादः। अस्मिन् एव क्रमे हरि ओम। हरि ओम। हरि ओम। ओह, अस्तु। धन्यवाद ज्ञापनाय मनीषा महोदयाम् आकारयामि। मनीषा महोदय, कृपया धन्यवादं प्रस्तौतु इति। अस्तु, सर्वेभ्यो नमो नमः।
अद्य अस्माकं संस्कृतसम्भाषणवर्गस्य प्रेरणासत्रे उपस्थाय अस्मान् बोधितवन्तः श्रीमन्तः मुख्यातिथिवर्येभ्यः संस्थानपक्षतः शिक्षकाणां पक्षतः प्रशिक्षकाणां पक्षतश्च मुहुर्मुहुः धन्यवादं वितनोमि। अत्र भवन्तः स्वस्य मूल्यं समयं दत्त्वा अस्मान् अनुगृहीतवन्तः बोधितवन्तश्च तस्य कृते सहृदयं भूरिशः धन्यवादाः। अग्रेपि भवतः सान्निध्यं मार्गदर्शनं च अस्मान् लभेत् इति निवेदनम्। अस्मिन् क्रमे अत्र उपस्थिताः सन्ति संस्थानस्य अधिकारिगणेषु अस्माकं निदेशकमहोदयः, संयोजकमहोदयाः, प्रशिक्षकाश्च, येषां महत् प्रयासेन इदं कार्यक्रमं साफल्येन पूर्णतां प्रति गच्छति। तेभ्यः सर्वेभ्योऽपि हार्दिकाः धन्यवादाः। इतोपि सत्रेऽस्मिन् भागं गृहीतवन्तः प्रत्यक्षरूपेण अप्रत्यक्षरूपेण वा भवेत्, भवतां सर्वेषामपि सहृदयं धन्यवादं विहरामि। अधुना एकं वारं पुनः सर्वेभ्यः धन्यवादं विहाय स्ववाणीं विरमामि। धन्यवादः। जी वदतु। या सर्वेषां कृते धन्यवादं दत्तवती तासां कृते अहं धन्यवादं वितनोमि। अग्रे शान्तिमन्त्रं कृत्वा कार्यक्रमस्य समापनं प्रति गच्छति। अतः समापनपूर्वं शान्तिमन्त्रं भवति। शान्तिमन्त्राय अहं शिवप्रताप महोदयं निवेदयामि। महोदय शान्तिमन्त्रं कृत्वा कार्यक्रमस्य समापनं कारयतु इति। हरि ओम, हरि ओम। मम ध्वनिः श्रूयते? नमः सर्वेभ्यः। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति इशारा, छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा, पावन संस्कृत धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। सर्वेभ्यो नमो नमः। धन्यवादः। पुनर्मिलामः। नमो नमः। धन्यवादः। नमो नमः। धन्यवादः सर्वेभ्यः। नमो नमः महोदय। नमः। नमो नमः महोदय।